त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव। नमो नमः। सप्तमी कक्षायाः रुचिरा इति पाठ्यपुस्तकस्य अनुशिक्षणे भवतां सर्वेषां हार्दिकम् अभिनन्दनम्। अद्य वयं प्रथमं पाठं पठामः। पाठस्य शीर्षकः अस्ति सुभाषितानि। सुभाषितम् इत्यत्र पदद्वयम् अस्ति। सु इत्यस्य अर्थः सुन्दरम्, उत्तमं, शोभनं भवति। भाषितम् इत्यस्य अर्थः वचनं, विचारः वा। सुभाषितम् पदस्य तात्पर्यं भवति सुन्दरं वचनं, शोभनं वचनं, गुड सेयिंग। सुभाषितम् इति एकवचनम् अस्ति। सुभाषितानि इति अत्र बहुवचनम् अस्ति। अधुना अहं पाठस्य वाचनं करोमि, अहं पठामि, भवन्तः सावधानं शृण्वन्तु। श्लोकाः अनेन प्रकारेण सन्ति। प्रथमः श्लोकः वर्तते पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितं मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। द्वितीयः श्लोकः सत्येन धार्यते पृथ्वी सत्येन तपते रविः सत्येन वाति वायुश्च सर्वं सत्ये प्रतिष्ठितम्। तृतीयः श्लोकः वर्तते दाने तपसि शौर्ये च विज्ञाने विनये नये विस्मयो न हि कर्तव्यो बहुरत्नावसुन्धरा। चतुर्थः श्लोकः ईदृशः अस्ति सद्भिरेव सहासीत सद्भिः कुर्वीत संगतिं सद्भिर्विवादं मैत्रीं च नासद्भिः किंचिदाचरेत्। पंचमः श्लोकः अस्ति धनधान्यप्रयोगेषु विद्यायाः संग्रहेषु च आहारे व्यवहारे च त्यक्तलज्जः सुखी भवेत्। षष्ठः अन्तिमः च श्लोकः ईदृशः वर्तते क्षमावसिकृतिर्लोके क्षमया किं न साध्यते शान्तिखड्गः करे यस्य किं करिष्यति दुर्जनः। इदानीं वयं पाठस्य विवरणं कुर्मः। प्रथमं सुभाषितं वयं पठामः। अत्र एकः प्रश्नः वर्तते यत् अस्यां भूमौ कानि कानि वस्तूनि सन्ति। अस्यां भूमौ कानि कानि वस्तूनि सन्ति। वयं कथयितुं शक्नुमः यत् अस्यां भूमौ पर्वतः, नदी,
वृक्षः, प्रस्तरः इत्यादीनि बहूनि वस्तूनि सन्ति। अन्यः प्रश्नः वर्तते, तत्र कानि कानि बहुमूल्यानि वस्तूनि सन्ति, जानन्ति वा? तत्र सुवर्णं, रजतं, माणिक्यं, मौक्तिकं, स्फटिकः इत्यादीनि बहुमूल्यानि वस्तूनि सन्ति। एतानि बहुमूल्यानि वस्तूनि सामान्यतया रत्नानि इति कथ्यन्ते, किन्तु अस्मिन् विषये सुभाषितं किं वदति, किं कथयति इति वयं पश्यामः। प्रथमे श्लोके सुभाषितं कथयति, पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितं मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। अस्मिन् सुभाषिते बहूनि पदानि सन्ति, अतएव सर्वप्रथमम् अहं पदानि विभज्य वदामि। पृथिव्यां त्रीणि रत्नानि जलम् अन्नं सुभाषितं मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। अधुना श्लोकस्य अन्वयः भविष्यति। अन्वयः किं भवति? यदा श्लोकस्य अर्थज्ञानाय पदानां पुनः व्यवस्थापनं वयं कुर्मः, तदा वाक्यं सरलं भवति। किन्तु श्लोके किं भवति? श्लोके तु पदानि इतस्ततः भवन्ति। एवं पदानां क्रमशः व्यवस्थापनं। ये पदानि इतस्ततः भवन्ति तेषां क्रमशः व्यवस्थापनम् एव अन्वयः इति कथ्यते। अन्वयः पदस्य तात्पर्यं पदानां क्रमशः व्यवस्थापनम् इति। तो अन्वयः ईदृशः वर्तते, पृथिव्यां त्रीणि रत्नानि सन्ति, जलम् अन्नं सुभाषितं च, परन्तु मूढैः पाषाणखण्डेषु एव रत्नसंज्ञा विधीयते। अधुना वयं व्याकरणं पश्यामः। पृथिवी इत्यस्य अर्थः भूमिः। पृथिवी इति ईकारान्त स्त्रीलिंग शब्दस्य सप्तमी विभक्तेः एकवचनं रूपम् अस्ति पृथिव्याम्। तो पृथिव्याम् इत्युक्ते भूमौ। त्रीणि इति संख्यावाचक शब्दः नपुंसक लिंगे अस्ति, सर्वदा बहुवचने एव भवति। त्रीणि रत्नानि पदस्य तात्पर्यं श्रेष्ठ वस्तूनि, आंग्लभाषायां जेम्स। रत्न इति अकारान्त नपुंसक लिंग शब्दस्य प्रथमा विभक्तेः द्वितीया विभक्तेः अपि बहुवचनस्य रूपं भवति रत्नानि। अधुना मूढैः इत्युक्ते मूर्खैः। मूढ इति अकारान्त पुल्लिंग शब्दस्य तृतीया विभक्तेः बहुवचनं रूपम् अस्ति मूढैः।
रत्न संज्ञा इत्युक्ते रत्नस्य नाम पाषाणखण्डेषु। अत्र पाषाणखण्ड, पाषाण पदस्य तात्पर्यं शिला भवति। पाषाण खण्ड इति अकारान्त पुल्लिंग शब्दस्य सप्तमी विभक्तेः बहुवचनं रूपम् अस्ति पाषाणखण्डेषु। विधीयते अत्र क्रियापदम् अस्ति। विधीयते अवगम्यते, समझा जाता है। विधीयते इति अत्र वि उपसर्गः अस्ति। धा धातुः लट् लकारस्य प्रथमपुरुषस्य एकवचनं रूपं भवति विधीयते। आत्मनेपदी रूपं भवति। पुनः वयं पश्यामः, सुभाषितस्य अर्थम् अवगच्छामः। पृथिव्यां त्रीणि रत्नानि। कति रत्नानि सन्ति? त्रीणि रत्नानि सन्ति। पृथिव्यां त्रीणि रत्नानि कानि सन्ति? पृथिव्यां त्रीणि रत्नानि जलम्, अन्नं, सुभाषितं च। किन्तु भवन्तः जानन्ति यत् पृथिव्यां तु बहूनि रत्नानि सन्ति। तर्हि किमर्थं सुभाषितं वदति पृथिव्यां त्रीणि एव रत्नानि? अत्र स्फटिकः, गोमेदः, माणिक्यं, मौक्तिकं, हीरकम् इत्यादीनि रत्नानि सन्ति न वा? सन्ति न वा? पश्यन्तु, स्फटिकः, गोमेदः, माणिक्यं, मौक्तिकं, हीरकम् इत्यादि विना अपि जीवनं शक्यम्। एभिः विना अपि वयं जीवितुं शक्नुमः। परन्तु जलं विना जीवनम् अशक्यं भवति। जलं विना वयं जीवितुं न शक्नुमः। भोजनं विना जीवनम् अशक्यम्। उत्तमं विचारं विना अपि अस्माकं जीवनं शक्यं न भवति। तस्मात् तत्कारणात् एतानि त्रीणि एव बहुमूल्यरत्नानि सन्ति। पुनः अत्र किं विधीयते? रत्नसंज्ञा विधीयते। किं विधीयते? रत्नसंज्ञा विधीयते। कैः रत्नसंज्ञा विधीयते? तो मूढैः रत्नसंज्ञा विधीयते। कुत्र रत्नसंज्ञा विधीयते? पाषाणखण्डेषु रत्नसंज्ञा विधीयते। अधुना तात्पर्यमस्ति जलं, भोजनं, सुवचनं च अस्माकं जीवने महत्वपूर्णानि सन्ति। यतो हि जलं विना जीवनम् अशक्यम्। भोजनं विना शरीरस्य पोषणम् असाध्यम् अस्ति। तथा सुवचनानि विना नैतिक विकासः न संभवति। तस्मात् बुद्धिमन्तः जनाः जलम्, अन्नं, सुभाषितं च अमूल्यरत्नानि इति वदन्ति। किन्तु सामान्याः जनाः शिलाखण्डेषु रत्नानि पश्यन्ति। हिंदी भाषायाम् अर्थं पश्यामः। पृथ्वी पर 3 ही रत्न हैं, जल, अन्न,
और सुभाषित, परंतु मूर्खों के द्वारा पत्थरों के टुकड़ों को ही रत्न का नाम दिया जाता है। रत्न संज्ञा, रत्न का नाम दिया जाता है। अस्तु, अयम इति प्रथमः श्लोकः। अधुना वयं द्वितीयं सुभाषितं पठामः। भवन्तः जानन्ति यत् अस्माकं देशस्य ध्येयवाक्यं किमस्ति? ध्येयवाक्यं, मूलकथन किमस्ति? जानन्ति किम्? शृणुत। अस्माकं भारतवर्षस्य ध्येयवाक्यम् अस्ति सत्यमेव जयते। सर्वत्र लिखितमस्ति सत्यमेव जयते, अर्थात सत्यस्य एव जयः भवति। अस्मिन् द्वितीये श्लोके सत्यस्य महत्त्वं वर्णितम् अस्ति। पश्यामः। सत्येन धार्यते पृथ्वी, सत्येन तपते रविः, सत्येन वाति वायुश्च, सर्वं सत्ये प्रतिष्ठितम्। अस्मिन् श्लोके पदानि सन्ति। पदविभागम् अहं करोमि। सत्येन धार्यते पृथ्वी, सत्येन तपते रविः, सत्येन वाति वायुः च, सर्वं सत्ये प्रतिष्ठितम्। इदानीम् अन्वयं पश्यामः। पृथ्वी सत्येन धार्यते, रविः सत्येन तपते, वायुः सत्येन वाति च, सर्वं सत्ये प्रतिष्ठितम्। सत्येन इत्यस्य अर्थः सत्यस्य द्वारा। सत्य इति अकारांत नपुंसक लिंग शब्दस्य तृतीया विभक्तेः बहुवचन रूप सत्येन एक वचन रूपम्। सत्येन इति अकारांत नपुंसक लिंग शब्दस्य तृतीया विभक्तेः एक वचन रूपम्। धार्यते इत्युक्त धार्यते इत्युक्ते धारणं क्रियते। धार्यते इति द्विधातोः लट् लकारस्य प्रथम पुरुषस्य एक वचनम् अस्ति। रविः इत्यस्य अर्थः सूर्यः भवति। रविः पदस्य तात्पर्यं सूर्यः। रविः पदस्य तात्पर्यं सूर्यः। रवि इति इकारांत पुल्लिंग शब्दस्य प्रथमा विभक्तेः एक वचनं रूपम् अस्ति। तपते तप धातोः लट् लकारे प्रथम पुरुषस्य एक वचनम् आत्मनेपदी रूपम् अस्ति। तपते। वायुः हवा। वाति वाति पदस्य तात्पर्यं वहति भवति। वा धातुः लट् लकारस्य प्रथम पुरुषस्य एक वचनं रूपम् अस्ति। वाति। सर्वं सर्वं संपूर्णं। सर्वनाम नपुंसक लिंगम रूपम सकलम। सत्ये सत्य शब्दस्य सत्य इति नपुंसक लिंग शब्दस्य सप्तमा विभक्तेः एक वचनं रूपम। प्रतिष्ठितम्
सम्यक रूपेण स्थितम, सम्यक रूपेण स्थितम प्रतिष्ठितम भवति। अधुना श्लोके 4 वाक्यानि सन्ति। पृथ्वी सत्येन धार्यते, रविः सत्येन तपते, वायुः सत्येन वाति, सर्वं सत्ये प्रतिष्ठितम्। कथं पृथ्वी सत्येन धृता अस्ति भवन्तः जानन्ति किम्? पृथिव्यां बहवः व्यवहाराः भवन्ति। सत्यस्य कारणेन व्यवहारः सुगमः भवति। यदि सत्यं नास्ति तर्हि पृथिव्याम् अनाचारः भवति, सर्वम् अव्यवस्थितं भवति। सत्येन एव पृथिव्याः सुस्थितिः भवति। पृथिवी सर्वेषां रक्षणं पोषणं च करोति। तस्मात् अस्माकं ऋषयः वदन्ति यत् पृथ्वी सत्येन धृता अस्ति। कथं सूर्यः सत्येन तपते? सूर्यः नियत समये उदयं प्राप्नोति तथा नियत समये अस्तं गच्छति। सूर्यः सर्वदा उष्णतां तापं वा ददाति। सः सर्वदा प्रकृतिनियमं पालयति। सः प्रकृतितत्त्वस्य उल्लङ्घनं न करोति। अतः उक्तं सूर्यः सत्येन तपते इति। वायुः सत्येन वाति। यथा सूर्यः प्रकृतिनियमं पालयति एवं वायुः अपि प्रकृतेः नियमं पालयति। मनीषिणः वदन्ति वायुः सत्यस्य कारणात् एव प्रवहति। सर्वं सत्ये प्रतिष्ठितं, सर्वं सत्ये प्रतिष्ठितं पदस्य तात्पर्यम् एवं प्रकृतेः सर्वाः शक्तयः स्वनियमं पालयन्ति। तत्र सत्यम् एव एकं विशिष्टं तत्त्वम् अस्ति। सत्यं विना न किमपि प्रचलति। अधुना श्लोकस्य तात्पर्यम् अवगच्छामः। अस्मिन् श्लोके सत्यस्य महत्त्वं निरूपितम् अस्ति। इयं भूमिः सत्येन धृता अस्ति। सूर्यः सत्येन एव तपते। वायुः अपि सत्यस्य आधारेण एव वहति। जगति संसारे विद्यमानं सर्वं सत्ये प्रतिष्ठितम् अस्ति। सत्यमेव सर्वेषाम् आधारमूलं शक्तिमूलं च भवति। अतः अस्माभिः सर्वदा सत्यस्य पालनं करणीयम्। हिंदी में अर्थ देखते हैं। सत्य के द्वारा पृथ्वी को धारण किया जाता है। सत्य के कारण ही सूर्य तपता है। सत्य के कारण से ही हवा बहती है और सब कुछ सत्य पर ही प्रतिष्ठित है, यानी सत्य में ही आधारित है। अस्तु।
अधुना वयं तृतीयं सुभाषितं पठामः। जनाः कुत्र कुत्र अहंकारं प्रदर्शयन्ति इति भवन्तः जानन्ति वा? जनाः कुत्र कुत्र अहंकारं प्रदर्शयन्ति? वयं कथयितुं शक्नुमः। धनेषु, विद्यायां, सौन्दर्ये इत्यादिषु स्थानेषु जनाः अहंकारं प्रदर्शयन्ति। तृतीयं सुभाषितं किं कथयति अस्मिन् विषये? शृणुत। दाने तपसि शौर्ये च विज्ञाने विनये नये विस्मयो नहि कर्तव्यो बहुरत्ना वसुन्धरा। अत्र सर्वप्रथमं वयं पदविभागं पश्यामः। पदानि सन्ति अस्मिन् श्लोके। दाने, तपसि, शौर्ये च, विज्ञाने, विनये, नये, विस्मयः न हि कर्तव्यः बहुरत्ना वसुन्धरा। अधुना वयम् अन्वयं कुर्मः। दाने, तपसि, शौर्ये, विज्ञाने, विनये, नये च विस्मयः न हि कर्तव्यः यतः वसुन्धरा बहुरत्ना अस्ति। दाने इत्यस्य अर्थः दानकार्येषु, तपसि इत्यस्य अर्थः तपस्यायां, शौर्ये इत्यस्य अर्थः पराक्रमे, विज्ञाने पदस्य तात्पर्यं विशिष्ट ज्ञाने, शास्त्र ज्ञाने च, विनये विनम्रतायां, नये इत्यस्य अर्थः भवति नीतौ, विस्मयः पदस्य तात्पर्यं भवति गर्वः, अहंकारः, न हि कर्तव्यः तात्पर्यं भवति न करणीयः। सम्प्रति वक्तुं शक्नुवन्ति कुत्र विस्मयः न हि कर्तव्यः। उत्तरं भवति दाने, तपसि, शौर्ये, विज्ञाने, विनये, नये च विस्मयः न कर्तव्यः। अत्र दाने, दान इति नपुंसक लिंग शब्दस्य सप्तमी विभक्तेः एकवचन रूपम् अस्ति। तपस्, तपसि इत्यस्य तपस् इति नपुंसक लिंग शब्दस्य सप्तमी विभक्तेः एकवचन रूपम् अस्ति। शौर्य इति पुल्लिंग शब्दस्य सप्तमी विभक्तेः एकवचन रूपम् अस्ति शौर्ये। विज्ञाने, विज्ञानम् इति नपुंसक लिंग शब्दस्य सप्तमी विभक्तेः एकवचनं रूपम्। विनये, विनय इति पुल्लिंग शब्दस्य सप्तमी विभक्तेः एकवचनं रूपम् अस्ति। नये, नय इति पुल्लिंग शब्दस्य सप्तमी विभक्तेः एकवचनं रूपम् अस्ति। पुनः किमर्थं विस्मयः न कर्तव्यः? यतः वसुन्धरा बहुरत्ना भवति, अतः विस्मयः न कर्तव्यः। वसुन्धरा बहुरत्ना इत्युक्ते भूमेः बहुरत्नैः युक्ता अस्ति। अर्थात् अस्माकं समाजे बहवः जनाः दानवीराः, शूरवीराः, धैर्यशालिनः, तपस्विनः, वैज्ञानिकः, नीतिज्ञाः,
विनयशीलाः च सन्ति। अतः एतादृशेषु विषयेषु अस्माभिः गर्वः न करणीयः। अधुना सुभाषितस्य तात्पर्यं वयं पश्यामः। यदि वयं कथयामः अहमेव दानी अस्मि, अहमेव तपस्वी अस्मि, अहम एव शूरवीरः अस्मि, अहम एव ज्ञानी अस्मि, एवं प्रकारेण अहंकारः न करणीयः। यतो हि एतादृशाः जनाः अस्मिन् लोके बहवः सन्ति। बहवः जनाः एतान् गुणान् धारयन्ति, न तु एकः एव। तस्मात् उक्तं वसुन्धरा बहुरत्नैः युक्ता अस्ति। हिंदी भाषायाम् अर्थः भवति किसी को भी अपने द्वारा दिए गए दान में, तपस्या में, वीरता में, शास्त्र ज्ञान में, नम्रता में, नीति में अहंकार नहीं करना चाहिए, क्योंकि ऐसे गुणों को धारण करने वाले इस संसार में बहुत लोग हैं, सिर्फ कोई एक नहीं। इसीलिए कहा गया है यह पृथ्वी अनेक रत्नों से युक्त है। अस्तु, अधुना वयं चतुर्थं सुभाषितं पठामः। अस्यां पृथिव्यां वयं जीवने बहुभिः जनैः सह वसामः। कीदृशैः जनैः सह व्यवहारः कर्तव्यः इति एतत् सुभाषितं वदति। जनैः सह केन प्रकारेण व्यवहर्तव्यम् अस्मिन् सुभाषिते दत्तम् अस्ति। श्लोकः ईदृशः वर्तते। सद्भिरेव सहासीत, सद्भिः कुर्वीत संगतिं, सद्भिर्विवादं मैत्रीं च न सद्भिः किंचिदाचरेत्। अत्र सर्वप्रथमं पदविभाजनं कुर्मः। सद्भिः एव सह आसीत, सद्भिः कुर्वीत संगतिं, सद्भिः विवादं मैत्रीं च न